श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 31 सर्गः। ततस्तमक्षोभ्यबलं लङ्काधिपतये चराः सुवेले राघवं शैले निविष्टं प्रत्यवेदयन्। चाराणां रावणः श्रुत्वा प्राप्तं रामं महाबलं जातोद्वेगो भवत्किञ्चित् सचिवान् इदमब्रवीत्। मन्त्रिणः शीघ्रमायान्तु सर्वे वै सुसमाहिताः अयं नो मन्त्रकालो हि सम्प्राप्त इति राक्षसाः। तस्य तच्छासनं श्रुत्वा मन्त्रिणोऽभ्यागमन् द्रुतं ततः समन्त्रयामास सचिवैः राक्षसैः सह। मन्त्रयित्वा स दुर्धर्षः क्षमं यत् समनन्तरं विसर्जयित्वा सचिवान् प्रविवेश स्वमालयम्। ततो राक्षसमाहूय विद्युज्जिह्वं महाबलं मायाविदं महामायः प्राविशद्यत्र मैथिली। विद्युज्जिह्वं च मायाग्नम् अब्रवीद्राक्षसाधिपः मोहयिष्यावहे सीतां मायया जनकात्मजाम्। शिरो मायामयं गृह्य राघवस्य निशाचरा त्वं मां समुपतिष्ठस्व महच्च सशरं धनुः। एवमुक्तस्तथेत्याह विद्युज्जिह्वो निशाचरः दर्शयामास तां मायां सुप्रयुक्तां स रावणे। तस्य तुष्टो भवद्राजा प्रददौ च विभूषणम्। अशोकवनिकायान्तु सीतादर्शनलालसः नैऋतानामधिपतिः संविवेश महाबलः। ततो दीनाम् अदैन्यार्हां ददर्श धनदानुजः अधोमुखीं शोकपराम् उपविष्टां महीतले। भर्तारमेव ध्यायन्तीम् अशोकवनिकां गताम् उपास्यमानां घोराभिः राक्षसीभिरितस्ततः। उपसृत्य ततः सीतां प्रहर्षं नाम कीर्तयन् इदं च वचनं धृष्टम् उवाच जनकात्मजाम्। सान्त्यमाना मया भद्रे यमुपाश्रित्य वल्गसे खरहन्ता सते भर्ता राघवः समरे हतः। छिन्नं ते सर्वतो मूलम् दर्पस्ते निहतो मया व्यसनेनात्मनः सीते मम भार्या भविष्यसि। विसृजे मां मतिं मूढे किं मृतेन करिष्यसि
भवस्व भद्रे भार्याणां सर्वासाम् ईश्वरी मम। अल्पपुण्ये निवृत्तार्थे मूढे पंडितमानिनी शृणु भर्तृवधं सीते घोरं वृत्रवधं यथा। समायातः समुद्रान्तं मां हन्तुं किल राघवः वानरेन्द्रप्रणीतेन बलेन महता वृतः। स निविष्टः समुद्रस्य पीड्यतीरमथोत्तरम् बलेन महता रामः व्रजत्यस्तं दिवाकरे। अथाध्वनिपरिश्रान्तम् अर्धरात्रे स्थितं बलं सुखसंसुप्तमासाद्य चारितं प्रथमं चरैः। तत्प्रहस्तप्रणीतेन बलेन महता मम बलमस्य हतं रात्रौ यत्र रामः स लक्ष्मणः। पट्टसान् परिघांश्चक्रान् दण्डान् खड्गान् महायशान् बाणजालानि शूलानि भास्वरान् कूटमुद्गरान् यष्टीश्च तोमरान् शक्तिः चक्राणि मुसलानि च उद्यम्योद्यम्य रक्षोभिः वानरेषु निपातिताः। अथ सुप्तस्य रामस्य प्रहस्तेन प्रमाधिना असक्तं कृतहस्तेन शिरश्छिन्नं महासिना। विभीषणः समुत्पत्य निगृहीतो यदृच्छया दिशः प्रव्राजितः सर्वैः लक्ष्मणः प्लवगैः सह। सुग्रीवो ग्रीवयासीते भग्नया प्लवगाधिपः निरस्तहनुकः सेते हनूमान् राक्षसैर्हतः। जाम्बवानथ जानुभ्याम् उत्पतन्निहतो युधि पट्टसैः बहुभिः छिन्नः निकृत्तः पादपो यथा। मैन्दश्च द्विविधश्चोभौ निहतौ वानरर्षभौ निःश्वसन्तौ रुदन्तौ च रुधिरेण परिप्लुतौ। असिना व्यायतौ छिन्नौ मध्ये ह्यरिनिषूदनौ अनुतिष्ठति मेदिन्यां पनसः पनसो यथा। नाराचैर्बहुभिः छिन्नः सेते दर्यां दरीमुखः कुमुदस्तु महातेजाः निष्कूजः सायकैः कृतः। अंगदो बहुभिश्छिन्नः शरैरासाद्य राक्षसैः पतितो रुधिरोद्गारी क्षितौ निपतितांगदः। हरयो मथिता नागैः अथ जातैस्तथा परे शायिता मृदिताश्चाश्वैः वायुवेगैरिवाम्बुदाः। प्रहृताश्च परे त्रस्ताः हन्यमाना जघन्यतः अभिद्रुतास्तु रक्षोभिः सिंहैरिव महाद्विपाः। सागरे पतिताः केचित् गगनमाश्रिताः रुक्षा वृक्षान् उपारूढाः
वानरीं वृत्तिमाश्रिताः। सागरस्य च तीरेषु शैलेषु च वनेषु च पिङ्गळास्ते विरूपाक्षैः बहुभिः बहवो हताः। एवं तव हतो भर्ता ससैन्यो मम सेनया क्षतजार्द्रं रजोध्वस्तम् इदं चास्याहृतं शिरः। ततः परमदुर्धर्षः रावणो राक्षसेश्वरः सीतायाम् उपशृण्वन्त्यां राक्षसीमिदमब्रवीत्। राक्षसं क्रूरकर्माणं विद्युज्जिह्वं त्वमानया येन तद्राघवशिरः सङ्ग्रामात् स्वयमाहृतम्। विद्युज्जिह्वस्ततो गृह्य शिरस्तत्सशरासनं प्रणामं शिरसा कृत्वा रावणस्याग्रतस्थितः। तमब्रवीत् ततो राजा रावणो राक्षसं स्थितम् विद्युज्जिह्वं महाजिह्वं समीपपरिवर्तिनम्। अग्रतः कुरु सीतायाः शीघ्रं दाशरथेः शिरः अवस्थां पश्चिमां भर्तुः कृपणा साधु पश्यतु। एवमुक्तं तु तद्रक्षः शिरस्तत्प्रियदर्शनम् उपनिक्षिप्य सीतायाः क्षिप्रम् अन्तरधीयत। रावणश्चापि चिक्षेप भास्वरं कार्मुकं महत् त्रिषु लोकेषु विख्यातं सीताम् इदमुवाच च। इदं तत् तव रामस्य कार्मुकं ज्यासमायुतम् इह प्रहस्तेनानीतं हत्वा तं निशिमानुषम्। स विद्युजिह्वेन सहैव तच्छिरः धनुश्च भूमौ विनिकीर्य रावणः विदेहराजस्य सुतां यशस्विनीं ततोऽब्रवीत् तां भवमेव शानुगा। इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 31 सर्गः।